ଦେଇଛନ୍ତି ଗରିବ ମଣିଷଙ୍କୁ ଖାଇବାକୁ। ତାପରେ ତାଙ୍କ ମନ ଖୁସି କରି ସେ ଆମକୁ ଦେଲେ, ପିଲା କୁଟୁମ୍ବ ସମସ୍ତେ ଖାଇବା ପାଇଁ। ସମସ୍ତେ ଖାଇ ମିଳିମିଶି ଆମ ଭାଇଙ୍କ ଉପରେ ବହୁତ ଖୁସି। ସବୁ ବର୍ଷ ଆମକୁ ଏମିତି ତାଙ୍କ ଥାଉ ଆମ ଉପରେ ଆଶୀର୍ବାଦ। ସେତିକି ଦରକାର। ଆଉ ସବୁ ଖୁସି ଅଛନ୍ତି? ଆଉ ସମସ୍ତେ ଖୁସି ଅଛନ୍ତି। ସାର୍ ବି ଅଛନ୍ତି, ସେ ଦେଖୁଛନ୍ତି, ଖାଇବା ପିଇବା ଠିକ୍ ଚାଲିଛି। ଆଉ ଖାଇବା ପିଇବା ଏଠୁ ଖାଉଛନ୍ତି। ହଉ, ଆସୁଛୁ। ହ୍ୟାଲୋ, ହାଇ, ନମସ୍କାର। ମୁଁ ଆପଣଙ୍କ ମହାରଣା ଫ୍ୟାମିଲି ବ୍ଲଗ୍ସକୁ ପୁଲକ। ଆଉ ଆଜି ହେଉଛି ମୋରି ବିଶ୍ୱକର୍ମା ପୂଜା ଆଉ ମୋର ଜିମ୍ ବି ପୂଜା ଆଉ ମୋର ଆଜି ବାର୍ଥଡ଼େ ସ୍ପେଶିଆଲ୍। ଆପଣଙ୍କୁ ଆଜି ବାର୍ଥଡ଼େ ସ୍ପେଶିଆଲ୍ କ'ଣ କ'ଣ ହେଉଛି, ଆପଣଙ୍କୁ ଆଜି ମୁଁ ଦେଖାଉଛି, ଦେଖନ୍ତୁ। ଯଜମାନସ୍ୟ ବ୍ୟବସାୟ ବାଣିଜ୍ୟ ବୃଦ୍ଧି ନିମିତ୍ତ ଭଗବାନ ଶ୍ରୀ ବିଷ୍ଣୁ ବିଶ୍ୱକର୍ମା ତୃତୀୟ ସାମ୍ବତ୍ସରିକ ବାର୍ଷିକ ବିଶ୍ୱକର୍ମା ପୂଜା କର୍ମାରମ୍ଭ କର୍ତ୍ତା ପ୍ରତିନିଧି ବିନାଶ କର୍ମ କରିଷ୍ୟେ ବଟୁ ଗ୍ରହଣେ ବିନିଯୋଗ ଶ୍ରୀ ବଟୁକାୟ ନମ, ବଟୁ ଭୈରବାୟ ଗନ୍ଧପୁଷ୍ପ ସମ୍ପାଦୟାମି। ତଞ୍ଚ ବଟୁ ସ୍ୱୟଂ ବ୍ରହ୍ମା ରୁଦ୍ର ବିଷ୍ଣୁ ପ୍ରଜାପତି ତଞ୍ଚ ସାବିତ୍ରୀ ଗାୟତ୍ରୀ ବଟୁଦେବ ନମସ୍ତୁତେ। କତସି କୁସୁମ ଶ୍ୟାମ ପଦ୍ମାକ୍ଷ ପିତବାସସ କଦମ୍ବ ମାଳିନ କୁସୁମ ଧାୟତ୍ୱା ନାସ୍ତି ଦୁର୍ଗତି। ଚନ୍ଦନସ୍ୟ ମହାପୁଣ୍ୟ ପବିତ୍ର ପାପନାଶନ ଆପଦା ହରତେ ନିତ୍ୟ ଲକ୍ଷ୍ମୀ ବସତି ସର୍ବଦା କ୍ରାନ୍ତି ଲକ୍ଷ୍ମୀ ତୃପ୍ତି ସୌଖ୍ୟ ସୌଭାଗ୍ୟ ମୁକୁଳ ମମ ଦଧାତୁ। ଚନ୍ଦନ ନିତ୍ୟ ସତତ ଧାରୟମ୍ୟହಂ କଶୁପକ୍ଷତ୍ରାୟୁଷ୍ବ ଜମଦଗ୍ନେତ୍ରାୟୁଷ୍ବ ଯଦେବାନତ୍ରାୟୁଷ୍ବ ତନ୍ମେ ଦୀର୍ଘାୟୁତ୍ୱାୟ ବଲାୟ ବର୍ଚସେ। ଧୌଳି ରାଜା ଦାମେନ୍ଦ୍ର ମହାବଳତେନ ତ୍ୱାମୁଘ୍ନାମି ଦକ୍ଷାମାଚଳମାଚଳ ବ୍ରତେନ ଦୀକ୍ଷାମାତ୍ମୋତି ଦୀକ୍ଷାମାତ୍ମୋତି ଦକ୍ଷିଣା ଦକ୍ଷିଣା ସଧର୍ମାତ୍ମୋତି ଶ୍ରଦ୍ଧାୟ ସତ୍ୟମାପ୍ୟତେ। ହରି ଓଁ ସ୍ୱସ୍ତି, ଶୁଭମସ୍ତୁ, ଶୁଭାନି ଭବତୁ। ଶ୍ରୀରାମ ପୁରୁଷୋତ୍ତମ ନର ହରି ନାରାୟଣ ରକ୍ଷକ ଶ୍ରୀନାଥ କରୁଣାନିଧି କ୍ଷିତିପତି ଯୋଗେଶ୍ୱର ମାଧବ କଂସାରୀ ଧନୁଜନ୍ତକ ହରି ଜଗତ ପ୍ରାଣଧୀପ କେଶବ ଗୋପୀନାଥ ଗଜେନ୍ଦ୍ର ମୋକ୍ଷଣ କରେ ହରି ପୂର୍ବ ହିତାୟ ଚ ଜଗତ ହିତାୟ କୃଷ୍ଣାୟ ଗୋବିନ୍ଦାୟ ନମଃ। ସଂଗାୟ ଭୂର୍ଭୁବସ୍ବ ଇଷ୍ଟଦେବ ତୃତୀୟ ପୂଜା କର୍ମ ବିନିଯୋଗ। ସର୍ବପ୍ରଥମ ଠାକୁର ହରେ ଜଗନ୍ନାଥ ମହାପ୍ରଭୁ ଜଗନ୍ନାଥ କୋଟି କୈବଲ୍ୟନାଥ କାଳିଆ ସାମଙ୍କୁ ସର୍ବୋତ୍ତର ସୁମରଣା କରନ୍ତୁ। ମହାପ୍ରସାଦ ସମ୍ମୁଖରେ ଅଛନ୍ତି। ଧ୍ୟାୟ ନୀଳାଚଳେଶ ତ୍ରିଭୁବନ ପୂଜିତ ପ୍ରଭୁ ଶାନ୍ତ ଲାବଣ୍ୟ ମୂର୍ତ୍ତି ରତ୍ନ ସିଂହାସନସ୍ଥಂ ଶତଦଳ କମଳେ ଯୋଗିନା ଧ୍ୟାନଗମ୍ୟ ଶଙ୍ଖ ଚକ୍ର ଗଦା ବୈଜୟନ୍ତୀ ଭୂଷିତ ଚଞ୍ଚଳା ବାଣୀ ସେବ୍ୟା ବ୍ରହ୍ମା ସୁରେନ୍ଦ୍ରୀ ବନ୍ଦ୍ୟ ପ୍ରହସିତ ବଦନେ ବ୍ରହ୍ମ ଦାରୁ ସ୍ମରାମି। ମହାପ୍ରଭୁ ଦାରୁ ବ୍ରହ୍ମ ଜଗନ୍ନାଥ ପାଦେ ସଚନ୍ଦନ ପୁଷ୍ପ ସମ୍ପାଦୟାମି। ନମସ୍କାର କରିବେ। ଅଷ୍ଟାଦଶାକ୍ଷର ଗୋପାଳ ମନ୍ତ୍ରସ୍ୟ ନାରଦ ଋଷି ଅନୁଷ୍ଟୁପ ଛନ୍ଦ ଗୋପାଳ ଚତୁର୍ଦ୍ଧାମୂର୍ତ୍ତି ଦେବତା ଯଜମାନ ବାଣିଜ୍ୟ ବ୍ୟବସାୟ ବୃଦ୍ଧି ହେତବେ ମହାଲକ୍ଷ୍ମୀ ଜଗନ୍ନାଥ ପୂଜନ ବିନିଯୋଗ। ଓಂ କ୍ଳୀଂ ଔଁ ଉଦୟାୟ କୃଷ୍ଣାୟ ସ୍ୱାଗତ ଶିଖାୟ। हस्ते पुष्पाख्यतं गृहीत्वा पुष्पाख्यतं धरन्तु। महाप्रभुं स्मरणा करन्तु। भुजे सेव्य वेणु शिरसि शिखिपीठं कटितटे दुकूलानेत्रान्ते सहज कटाक्ष विदधते सदा श्रीमद्वृन्दावन वसति लीलया परिचयो जगन्नाथ स्वामी प्रभु नयन पथगामी भवतु मे। जगन्नाथ स्वामी प्रभु नयन पथगामी भवतु मे। जगन्नाथ स्वामी प्रभु नयन पथगामी भवतु मे। महाम्बोधिस्थिरे कनकरुचिरे नीलशिखरे वसन्त स्वामी प्रभु नयन पथगामी भवतु मे। जगन्नाथ स्वामी प्रभु नयन पथगामी भवतु मे। जगन्नाथ स्वामी प्रभु नयन पथगामी भवतु मे। महाप्रभु जगन्नाथ कृष्णाय गोविंदाय भवाय। चतुर्धामूर्ति जगन्नाथ महाप्रभु पदचरणारविन्द जुगले सचन्दन ध्यान पुष्प सम्पादयामि। महाप्रभु नमस्कार विकर जगदानुकरदाय ଘଣ୍ଟଟା ବାଜୁଛି। सचन्दन ध्यान परमायः च विश्वकर्मा देव अत्रोधिष्ठान गुरु पूजा यजमान पूजा घर्मितो भगवान कामहं कुरन्तु आगच्छ भगवान देव स्थान यात्री स्त्री भव प्रभु तव पूजा करिष्यामि। यजमान मंगल हेतु आवाहन संस्थापन संध्यान गणपति सर्वत्र संस्कृति विश्वकर्मदेव प्रभु आसन सम्पादयामि। भगवान विश्वकर्म प्रभु पादासन नमः। भगवान विश्वकर्म पाद्य स्वाहा। भगवान विश्वकर्मा अर्घ्य स्वाहा। भगवान विश्वकर्मा प्रभु बन्धुर नमः। भगवान विश्वकर्मा प्रभु पुष्पाणि औषधः। भगवान विश्वकर्मा प्रभु धूप स्वाहा। भगवान विश्वकर्मा प्रभु दीप स्वाहा। धूपदीपार्थयाचम्यकं सदा नैवेद्यः। ओम विष्णु मुलेन वृक्षणपुटकाय ताडनकवचनवगुण्ठनः धर्माय कर्मदेव गन्धपुष्प सम्पादयामि। नमस्कार स्वस्ति न पूषा विश्ववेदा स्वस्ति न प्राज्ञो स्वस्ति न बृहस्पतिर्दधातु रुद्राकर्मण्यानपायन दुःखासनदुहमित्वा स्वभवसौभवाय मृतमहं गुरुतरः परमविदताः परमगुरुबुद्ध्यता पुनस्त्वा विद्या रुद्रावसरसंगता से पुनर्ब्रह्मण वसुनिधिः ଚଳିଯିବ। ओम पुनर्ब्रह्मण वसुनिधि यज्ञे धृततनवबुद्धेषु सत्या ଗରମ ହେଇଯିବ। ओम भूर्भुवस्व सत्यासंतुजमानस्य पूर्णबाह्यपक्षु वसन्तु। ओम भूर्भुवस्वः विष्णवे नमः। विष्णुं परिव्याध्याय नमः। ओम श्री प्रतिष्ठान पूजा यजमान पूजा घूर्णित वैदिक नामाग्नये आद्य आसन नमो आद्य पादासन आद्य अर्घ्य गन्ध पुष्प धूपदीपार्यै आचमनीयकं सदा वैदिक नामाग्नये धूपदीपार्याचमन सदा प्राण प्राण तन व्यानापनयेत्याचमनीयकं स्वधाः। ओम ततः पुष्पाञ्जलि आसीन तरुणाम्बुज परिपदद्वन्द्वेन च स्वस्तिका कारणार्थ तृतीय पाद कमल स्वर्गे प्रसाद्य स्थित पृष्ठस्तेन वृषधनुता स्कन्धेन उपासित नानाकल्पमनोहर सोमभीत स्वाहा स्वाधालङ्कार कृत भगवान् अग्निदेवताः भस्मत स्वाहा। इदं वरुणा अग्निवरुणाभ्यां पुष्पोपयप्रणवरुणाणो विडिभगं स्वाहायति स्वाहा। इदम् अग्निवरुणाभ्यां कमलयाश्चाग्निशयनाभिः स्वस्ति वाचस्पतितमयासि वयामि यज्ञवासाय देवेशजं स्वाहा। इदमग्नः इदमग्नये त्वं भूर्भुवस्व पुष्पाञ्जलिः भूर्भुवस्व भगवान् गणेशं सुमना करन्तु शताङ्गमं शताहं भूर्भुवस्वः। ध्याये सत्यसिंहगत विनायकममदिगिबाहु मध्ययुगे तृतीया तु मयूरवाहनम देवाय स्वाय भद्रहाय इन्द्रादिदशलिकबलेभ्यः स्वाहा इन्द्रबलेभ्यः ब्राह्मणदेवीमाभो गुरुकमणदेवी स्वाहा गुरुकमणदेवी। ओम भूर्भुवस्वः दुर्गसुत गोविन्द वासुदेव जगत्पति देहि मे तनय कृष्ण तमहो शरणागत स्वाहा। इदं सन्तानगोपालदेवाय ओं त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनुर्वारूपमिव बन्धनान् मृत्युमुख्यमामृतं स्वाहा। इदं भवसिद्धेश्वर महादेवाय ओं नमः शिवाय अखण्डलमणिदेवाय स्वाहा। इदं अरविनाथाय ओं नमः शिवाय मृगराजदेवाय स्वाहा। इदं मृगराजदेवाय ओं नमः शिवाय कालिपुरेश्वराय स्वाहा। इदं कालिपुरेश्वराय ओं नमः शिवाय करनाथ महादेवाय स्वाहा। इदं करनाथाय ओं नमः शिवाय द्वादश ज्योतिर्लिंग महादेवाय स्वाहा। इदं ज्योतिर्लिंगदेवाय ओं अम्बे अम्बिकबालिके नमानयति कश्चन स्वस्तु वसुदेवं परिवासिनं पार्वती स्वाहा। इदं पार्वतीदेवी ओम भगवतिष्ठ पुरुषकिञ्चवे शिवहर्म समुपसख्य ह्रूं द्रव्य भगवति शर्मा जय दुर्गादेवी स्वाहा। इदं जय दुर्गादेवी ओं जातवेदस्य सर्वाम सममात्योतमित्रहातिवेद तन्न प्रसिद्धुराण विश्वनामेव सिन्धुदुरितदग्निकं कालीदेवी स्वाहा। इदं कालीदेवी। ओम भूर्भुवस्वजगेन यज्ञवैजन्तदेवा तानि धर्माणि प्रथमानम्यासन् ते हनाकमहिमानसुतं तत्र प्रवेशात् सन्निधिदेवः इष्टदेव प्रीत्यर्थे आरत्यर्थे विनियोग समस्त छुड़ा हुन्तु। ओम भूर्भुवस्व सुवृद्धि लम्बोदर नमस्तुभ्य ସତତମଦପ୍ରିୟ ଅବିଘ୍नं କୁରୁ ମେ ଦେବ ସର୍ବକାର୍ଯ୍ୟେଷୁ ସର୍ବଦା। ଗୋଟେ ନଡ଼ିଆ ଏଠି ବାଡ଼େଇକି ଟିକେ ଟିକେ ପାଣି ପକେଇଦେବେ। ନାସ୍ତିକ ବାଡ଼େ ପୁରା ଫଟେଇବେ। ବକ୍ରତୁଣ୍ଡ ଆସିଲା, ବକ୍ରତୁଣ୍ଡ ମହାକାୟ ସୂର୍ଯ୍ୟ ସମପ୍ରଭ ନିର୍ବିଘ୍नं କୁରୁ ମେ ଦେବ ସର୍ବକାର୍ଯ୍ୟେଷୁ ସର୍ବଦା। ଭଗବାନ ଗଣେଶ ଜଗନ୍ନାଥଙ୍କୁ ଚିନ୍ତନ କରି ଦକ୍ଷିଣ ପାଦ ଭିତରେ ପକେଇ ଚାଲ। ଦକ୍ଷିଣ ଗୋଡ଼, ଡାହାଣ ଗୋଡ଼। ହଁ, ଓମ୍ ମଙ୍ଗଳ ଭଗବାନ ବିଷ୍ଣୁ ମଙ୍ଗଳ ମଧୁସୂଦନ ମଙ୍ଗଳ। श्यामि यजमानं यन्त्रराजाय विद्महे वरप्रदाय धीमहि तन्न तन्त्रः प्रचोदयात्। ॐ भूर्भुवस्सुः विश्वकर्मदेवाय नमः। देवाय कैकालिस्वरूपाय सर्वेभ्यो देवताभ्यो नमो नमः। ॐ भूर्भुवस्सुः देवशिल्पी महाभाग मयि देवशिल्पी महाभाग शिल्पकार्यकारक सर्वसिद्धिप्रदाम्यहं विश्वकर्मा नमाम्यहम्। भगवान विश्वकर्मा स्वरूपः सर्वेभ्यो यन्त्रदेवता गन्धमन्त्रपुष्पाञ्जलि सम्पादयामि। नाना सुगन्धि पुष्पाणि यथा काले भवानि च पुष्पाञ्जलि मया देव। गृहाण परमेश्वर भगवान विश्वकर्मा स्वरूपा सर्वेभ्यः पुष्पाणि समर्पयामि। आवाहित इष्टदेवता सर्वेभ्यो विश्वकर्मा देवाय पुष्पाणि समर्पयामि। ଭିଡ଼ିଓଟା ଏମିତି ଗଲ ନା ଏମିତି। ଛୁଆଗୁଡ଼ା ଆମର ଅଛନ୍ତି। ମୁଁ ତ ଇଆଡ଼େ ବୁଲ। Video video. ଏଇଥିରୁ ନେଇଯିବ। ସେଣ୍ଡ କରିଦେବ। ଭାଇଙ୍କର। ଲାଜ ଲାଗୁଛି। ଭାଇ, ଠିଆ ହୁଅ।